எப்படி இந்த காலேஜு யூனிவர்சிட்டியில் செமினார்கள்லாம் நடத்துகிறாளோ அது மாதிரி நிறைய சபைகள்லாம் நடத்தி நிறைய ரிசர்ச் எல்லாம் பண்ணி வேதங்கள் நமக்காக வந்திருக்கு. வேதாகா சர்வஹிதார்த்தாய, அந்த வேதங்களை சரியான முறையில் பாதுகாத்து வித்யை ரட்சிப்போம், வித்வான்களை போஷிப்போங்கிற நல்ல உத்தேசத்தோடு இந்த காரியக்கிரமங்கள் மேன்மேலும் வருஷா வருஷம் ஒவ்வொரு ப்ரோக்ராமை இது மாதிரி செலக்ட் பண்ணி எடுத்துட்டு இந்த ரிக்வேத பிரச்சாரம், வேத பிரச்சாரம்க்காக எல்லாரும் சேர்ந்து வேலை பண்ணி எந்த ஒரு உத்தேசத்துக்காக பெரியவா அந்த காலத்தில் 17 ரூபாயிலேருந்து ஆரம்பித்து நட்சத்திர காணிக்கைன்னு ஆரம்பித்து அவளுக்கெல்லாம் பிரசாதங்கள்லாம் அமிச்சு அப்படி ஒரு சமுதாய இயக்கமாக இதை பண்ண. அதனால எல்லாரும் ஈடுபட்டுக்கணும், அதில் எல்லாரும் ஈடுபட்டுக்கணுங்கிறது தான் ஆஸ்திகா. எல்லாருமே இந்த வேத வித்தியை வளர்க்கறதுல, சாஸ்திர வித்தியை வளர்க்கறதுல ஈடுபடணும். ஹர ஹர நம பார்வதி பதயே, ஹர ஹர மகாதேவ. अथ सप्तमाष्टके प्रथमोऽध्यायः। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। प्रणाः इन्दो इन्दो महे इन्दो इति इन्दो महेतने तना ऊर्मिं ऊर्मिं न बिभ्रात् बिभ्रादर्शसि अर्षसीत्यर्षसि अभिदेवान् देवान् अयास्याः अयास्य इत्ययास्याः मते जुष्टः जुष्टो धिया धिया हितः हितः सोमाः सोमो हिन्वे हिन्वे परावती परावतीति परावती विप्रस्य धारया धारया कविः कविरिति कविः अयं देवेषु देवेषु जागृहिभिः जागृहिभिः सुतः सुत एति एति पवित्रे पवित्र आ एत्या सोमो याति याति विचर्षणिः विचर्षणिरिति विचर्षणिः सनाः नः पवस्व पवस्व वाजयुः वाजयुश्चक्राणः वाजयिरिति वाजयुः चक्राणश्चारुम् चारुमध्वरम् अध्वरमित्यध्वरम् बर्हिष्मान् आविवासति आविवासति विवासतीति विवासति सनाः नो भगाय भगाय वायवे वायवे विप्रवीरः विप्रवीरः सदा वृधः विप्रवीर इति विप्रवीरः सदा वृध इति सदा वृधः सोमो देवेषु देवेष्वायमत् आयमत् यमतिति यमत् सनाः नो अद्य अद्य वसुत्वये वसुत्वये क्रतुवित् क्रतुविद्गातुवित्तापः क्रतुविदिति क्रतुवित् गातुवित्तमगिति गातुवित् तमः वाजं जेषि जेषि श्रवाः श्रवो बृहत् बृहदिति बृहत् स पवस्व पवस्व मदाय मदायकं कं नृचक्षा आह नृचक्षा देववीतये नृचक्षा इति नृचक्षा आह देववीतय इति देववीतये इन्दविन्द्राय इन्दो इति इन्दो इन्द्राय पीतये पीतय इति पीतये सनाः नो अर्ष अर्षाभि अभिदूत्यम् दूत्या अन्त्वम् त्वमिन्द्राय इन्द्राय तोषसे तोषस इति तोषसे देवान् सखिभ्यः सखिभ्य आवरम् सखिभ्य इति सखिभ्यः आवरम् वरमिति वरम् उत त्वाम् त्वामरुणम् अरुणम् वयम् वयम् गोभिः गोभिरञ्ज्मः अञ्ज्मो मदाय मदायकम् कमिति कम् विनाः नो राये राये दुराः दुरो वृधि वृधीति वृधि। अत्यो पवित्रम् ॐ यत्यो पवित्रहमक्रमेत् अक्रमेद्वाजी वाजी धुरम् धुरन्न न यामानि यामनीति यामहनि इन्दुर्देवेषु देवेषु पत्यते पत्यत पत्यते समे सखा आयः येमिते सखा आयो अस्वरन् अस्वरन् वने वने क्रीळन्तम् क्रीळन्तमत्याविम् अत्याविमित्यति अविम् इन्दुम् नावाः नावा अनोषत अनोषतेत्यनोषत तया आपवस्व पवस्व धारया धारया यया यया आपीतः पीतो विचक्षासे विचक्षासगिते विचक्षासे इन्दो स्तोत्रे इन्दो इति इन्दो स्तोत्रे सुवीर्यम् सुवीर्यमिति सुवीर्यम् असर्ग्रम् देववीतये देववीतयेत्या आसः देववीतय इति देववीतये अत्या आसः कृत्या आयिव कृत्या आयिवेति कृत्या आह इव क्षरन्तः पर्वतावृधाः पर्वतवृधयते पर्वतवृधाः परिष्कृता सगिन्दवः परिकृता सगिति परिकृतासः इन्दवो योषे एव पित्र्या आवति योषे वेति योषा इव पित्र्यवतीति पित्र्यवति वायुम् सोमा आह सोमा असृक्षत असृक्षतेत्यासृक्षत एते सोमा आसः सोमा आस इन्दवः इन्दवः प्रयस्वन्तः प्रयस्वन्तश्चमो चमो सुताः चमो इति चमो सुता इति सुताः इन्द्रम् वर्धन्ति वर्धन्ति कर्माभिः कर्माभिरिति कर्मभिः आधा आवत धावता सहस्यः सहस्यः शुक्रा सहस्य इति सुहस्यः शुक्रा गृह्णीत गृह्णीत मन्थिना मन्थिनेति मन्थिना गोभिः श्रीणीत श्रीणीत मत्सरम् मत्सरमिति मत्सरम् स पवस्व पवस्व धनञ्जय धनञ्जय प्रयन्ता धनञ्जयेति धनञ्जय प्रयन्ता राधासः प्रयन्तेति प्रयन्ता राधासो महः महयते महः अस्मभ्यम् सोम सोम गातुवित् गातुविदिति गातुवित् एतम् मृजन्ति मृजन्ति मर्ज्यम् मर्ज्यम् पवहमानम् पवहमानम् दश दश क्षिपाः क्षिप इति क्षिपाः इन्द्राय मत्सरम् मत्सरम् मदम् मदमिति मदम् अजा सोमाः सोमः सुकृत्यजा सुकृत्यजा महः सुकृत्यजेति सुकृत्यजा महश्चिहित् चिदभि अभ्याबध्वत अबध्वतेत्यहबध्वत मन्दानवत् उद्वृषायते वृषयत इति वृषयते कृतानीत् इदस्य अस्य कर्त्वा कर्त्वा चेतन्ते चेतन्ते दस्युदर्हण दस्युदर्हणेति दस्युदर्हण ऋणा च धृष्णुः धृष्णुश्चायते चयत इति जगते आत्सोमाः सोमा इन्द्रियः इन्द्रियो रसाः रसो वज्राः वज्रः सहस्रसाः सहस्रता भूपत् सहस्रसा इति सहस्रसाः भुवते भुवत् उक्थं यत् यदस्य अस्य जायते जाजात इति जायते स्वयं कविः कविर्विधर्तरि विधर्तरि विप्राय विधर्तरेति विधर्तरि विप्राय रत्नम् रत्नामिच्छति इच्छतीति इच्छति इति मर्मृज्यते मर्मृज्यते धियाः धिय इति धियाः सिषासतो रयीणाम् सिषासतुरिति सिषासतोः रयीणाम् वाजेषु वाजेष्वर्वहतामिव अर्वातामिवेत्यर्वाताम् इव भरे एष जिज्ञुषाम् जिज्ञुषा आपसि असेत्यासि तन्त्वा त्वा नृम्णानि नृम्णानि बिभ्रातम् बिभ्रातम् सधस्थे एषु महः सधस्थेष्विति सधस्थे एषु महो दिवः दिवजते दिवः चारुम् सुकृत्यया सुकृत्यये महे सुकृत्ययेति सुकृत्यया ईमहजते ईमहे संरक्तधृष्णुमुख्यम् संरक्तधृष्णुमिति संरक्तधृष्णुम् मुख्यम् महामाहिव्रतम् महामाहिव्रतम् मदम् महामाहिव्रतमिति महामाहिव्रतम् मदमिति मदम् शतम् पुराः पुरोरुरुक्षणिम् रुरुक्षणिमिति रुरुक्षणिम् अतस्त्वा त्वा रजिम् रजिमभि अभिराजानम् राजानम् सुक्रतो दिवः सुक्रतो इति सुक्रतो दिव इति दिवः सुपर्णो अव्यथिः सुपर्ण इति सुपर्णः अव्यथिर्भरत् भरतिति भरत् विश्वस्मा इत्स्वाहा स्वर्दृशे दृशे साधारणम् साधारणम् रजस्तुरम् रजस्तुरमिति रजःतुरम् गोपामृतस्य ऋतस्य विः विर्भारत् भरतिति भरत् अधा आहिन्वानः हिन्वान इन्द्रियम् इन्द्रियम् ज्यायाः ज्यायो महित्वम् महित्वमानशे महित्वमिति महित्वम् आनशयत्या आनशे अभिष्टिकृत् विचर्षणिः अभिष्टिकृदित्यभिष्टिकृत् विचर्षणिरिति विचर्षणिः पवस्व वृष्टिम् वृष्टिमासु आसु सुनाः नोपाम् अपामूर्मिम् ऊर्मिम् दिवः दिवस्परि परीति परि अयक्ष्मा बृहतेः बृहतेरिषाः इष इतीषाः तया पवस्व पवस्व धाराया धाराया यजा यजा गावाः गावा इह इहागमन् आगमन्नित्यागमन् जन्या आस उपहनः नो गृहम् गृहमिति गृहम् घृतम् पवस्व पवस्व धाराया धाराया यज्ञेषु यज्ञेषु देववीतमः देववीतमगिति देववीतमः अस्मभ्यम् वृष्टिम् वृष्टिमापहव आपहव पवेति पव सनाः न ऊर्जे ऊर्जे व्या अव्ययम् अव्ययम् पवित्रम् पवित्रम् धाव धाव धारहज धारयेत् धारहज देवासः शृण्वन् शृण्वन् हि हिकम् कमिति हिकम् पवमानो अशिष्यदत् अशिष्यदद्रक्षांसि अशिष्यददित्यशिष्यदत् रक्षांसि पदङ्घानत् अपदङ्घानदित्यपदङ्घानत् प्रत्नवद् रोचयन् प्रत्नवदिति प्रत्नवत् रोचयन् रुचाः रुच इति रुचाः उत्ते ते शुष्मा आसः शुष्मा आस ईरते ईरते सिन्धोः सिन्धोरोर्मेरिव ऊर्मेरिव स्वनः ऊर्मेरिवेत्यूर्मेः इव स्वनयति स्वनः वानस्य चोदय चोदया पविम् पविमिति पविम् प्रसवेते प्रसवयति प्रसवे त उत् उदीरते ईरते तिस्रः तिस्रो वाचाः वाचो मखस्युवाः मखस्युवयति मखस्युवाः यदव्ये अव्ययेषि एषि सानहवि सानवीति सानहवि अव्यो वारे वारे परि परिप्रियम् प्रियम् हरिम् हरिम् हिन्वन्ति हिन्वन्त्यद्रिभिः अद्रिभिरित्यद्रिभिः पपहपादम् मधुश्च्युतम् मधुश्च्युतमिति मधुश्च्युतम् आपवस्वमदिन्दमपवित्रम् धारायागवे अर्कस्य योनिमासदम् सपहवस्व पवस्वमदिन्तमा मदिन्तमगोभिः मदिन्तमेतिः मदिन्नतम गोभिरञ्जानः अञ्जानो अक्तुभिः अक्तुभिरित्यक्तुभिः इन्द्रविन्द्राय इन्दो इतीन्दो इन्द्राय पीतये पीतय इति पीतये अध्वर्यो अद्रिभिः अध्वर्यो इत्यध्वर्यो अद्रिभिः सुतम् अद्रिभिरित्यद्रिभिः सुतम् सोमम् सोमम् पवित्रे पवित्र आसृज आसृज सृजेति सृज पुनीहीन्द्राय इन्द्राय पातहवे पाताव इति पातहवे दिवः पीयूषम् पीयूषामुत्तमम् उत्तमम् सोमम् उत्तममित्युत्तमम् सोपमिन्द्राय इन्द्राय वज्रिणे वज्रिण इति वज्रिणे सुनोता मधुमत्तमम् मधुमत्तममिति मधुमत्तमम् तपत्ये त्यजन्तो इन्दो अन्धसः इन्दो इति इन्दो अन्धसो देवाः देवा मधोः मधोर्वि व्यश्नते। अश्नत इत्यश्नते पवमानस्य मरुताः मरुत इति मरुताः त्वं हि सोम सोमवर्धयन् सुतः सुतो मदाय मदाय भूर्णाय इति भूर्णाय वृषन् स्तोतारम् स्तोतारामूतये ऊतयित्यूतये अभ्यर्ष हर्ष विचक्षण विचक्षण पवित्रम् विचक्षणेति विचक्षण पवित्रम् धाराजा सुतः सुत इति सुतः अभिवाचम् वाचामुत उत श्रवाः श्रव इति श्रवाः परिद्युक्षः द्युक्षः सनद्राजिः सनद्राजिर्भरात् सनद्राजिरिति सनद्राजिः भरद्वाजम् वाजन्नः नो अन्धस अन्धसेत्यन्धस सुवानो अर्ष हर्ष पवित्रे पवित्र आ येत्या तव प्रत्नेभिः प्रत्नेभिरध्वाभिः अध्वाभिरव्याः अध्वाभिरित्यध्वभिः अव्यो वारे वारे परि परिप्रियः प्रिय इति प्रियः सहस्राधारो यात् सहस्राधार इति सहस्राधारः यात्तना तनेति तना चरुर्न न यः यस्तं तमीङ्खय ईङ्खयेन्दो इन्दो न इन्दो इतीन्दो न दानम् दानहमीङ्खय ईङ्खयेति ईङ्खय वधैर्वाधस्नो वधस्नवीङ्खय वधस्नो इति वधस्नो ईङ्खयेति ईङ्खय शुष्मम् शुष्मामिन्दो इन्दवेशाम् इन्दो इति इन्दो येषाम् पुरोहूत पुरोहूत जनानाम् पुरोहूतेति पुरोहूत जनानामिति जनानाम् यो अस्मान् अस्मान् आदिते एषति आदिते एषति शतन्नाः न इन्दो इन्द ऊतिभिः इन्दो इति इन्दो ऊतिभिः सहस्रम् ऊतिभिरित्यूतिभिः सहस्रम् वा शुचीनाम् शुचीनामिति शुचीनाम् पवस्व मह्मयद्राजिः मह्मयद्राजिरिति मह्मयद्राजिः उत्ते ते शुष्मा आसः शुष्मा आसो अस्थुः अस्थू रक्षाः रक्षो भिन्दन्ताः भिन्दन्तो अद्रिवः अद्रिवयत्यद्रिवः नुदस्वयाः याः पारिस्पृधाः परिस्पृधयते परिस्पृधाः अजानी जघ्निः निजघ्निरोजहसा निजघ्निरिति निजघ्निः ओजहसा रथसङ्गे रथसङ्गे धने रथसङ्गयते रथसङ्गे धने हिते हितयते हिते स्तवा अबिभ्युषा अबिभ्युषा हृदा हृदेते हृदा अस्य व्रतानि व्रतानि नाधृषे आधृषे पवहमानस्य आधृषयत्याधृषे पवहमानस्य दूढ्या दुर्ध्येति दुर्ध्या रुजयः यस्त्वा त्वा पृतन्यते पृतन्यते ते पृतन्यते तं हिन्वन्ति हिन्वन्ति मदच्युतं मदच्युतं हरिं मदच्युतमिति मदच्युतं हरिं नदेषु नदेषु वाजिनं वाजिनमिति वाजिनम् इन्दुमिन्द्रा आहय इन्द्रा आहय मत्सरं मत्सरमिति मत्सरम् अस्य प्रत्नां प्रत्नामनो अनुद्युतं द्युतं शुक्रं शुक्रं दुह्रे दुह्रे अह्रायः अह्राय इत्यह्रायः पयः सहस्रतां सहस्रतामृषिं सहस्रतामिति सहस्रतां ऋषिमित्ऋषिम् अयं सूर्य इव सूर्यायिवोपदृग् सूर्यः जिपेति सूर्याः इव उपदृगयम् उपदृगित्योपदृग् अयं सरांसि सरांसि धावति धावतीति धावति सप्त प्रवताः प्रवत आदिवम् प्रवतयति प्रवताः आदिवम् दिवमिति दिवम् अयं विश्वानि विश्वानि तिष्ठति तिष्ठति पुराणः पुराणो भुवः भुवानोपरि उपरीत्युपरि सोमो देवः देवो न सूर्याः सूर्य इति सूर्याः परिणः नो देववीतये देववीतये वाजान्। देववीतय इति देवावीतये। वाजा अर्षसि अर्षसि गोमहतः गोपात इति गोमातः। पुनानयन्तो इन्दविन्द्रयोः इन्दो इति इन्दो इन्द्रजरुति इन्द्रयोः। यवं यवन्नः यवं यवमिति यवं यवं नो अन्धसा अन्धसा पुष्टं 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 परि पुष्टं पुष्टमिति पुष्टं पुष्टं परिस्रव स्रवेति स्रव। सोमविश्वा विश्वा च सौभागा सौभगेति सौभागा। इन्दो यथा इन्दो इति इन्दो यथा तव तव स्तवाः स्तवो यथा यथा ते ते जातं जातमन्धासः अन्धासजित्यन्धासः। निबर्हिषि बर्हिषि प्रिये प्रिये सातः सद इति सतः। उतनाः नो गोवित् गोविदश्ववित् गोविदिते गोवित्। अश्ववित् पवस्व अश्वविदित्यश्ववित् पवस्व सोम सोमान्धसा अन्धसेत्यन्धसा। मक्षूतः मेभिरहाभिः मक्षुता मेभिरिति मक्षुता मेभिः आभिरित्यहभिः। यो जिनाति जिनाति न जीयते जीयते हन्ति हन्ति शत्रुं शत्रुमभीत्य अभीत्येत्याभित्य सपवस्व पवस्व सहस्रजित् सहस्रजिदिति सहस्रजित्। परिसोमाः सोमा ऋतं ऋतं बृहत् बृहदाशुः आशुः पवित्रे पवित्रे अर्षति अर्षतीत्यर्षति। विघ्नन् रक्षांसि विघ्नन्निति विघ्नन् रक्षांसि देवयोः देवयोरिति देवयोः। यत्सोमाः सोमो वाचं वाचमर्षति अर्षति शतं शतं धाराः धारा अपस्युवाः अपस्युवयत्यपस्युवाः। इन्द्रस्य सख्यं सख्यमा आविशन् आविशन्नित्या आविशन्। अभित्वा त्वा योषानः योषानो दश दश जातं जारन् न कन्या कन्या अनूषत अनूषतेत्यानूषत। मृज्यसे सोम सोम सातजे सातज इति सातजे। त्वमिन्द्राय इन्द्राय विष्णवे विष्णवे स्वादुः स्वादुरिन्दो इन्दो परि इन्दो इति इन्दो परिस्रव स्रवेति स्रव। नृन् स्तोतॄन् स्तोतॄन् पाहि पाह्यंहासः अंहातजित्यंहासः। प्रते ते धाराः धारा असश्चताः असश्चतो दिवः दिवो न नयन्ति यन्ति वृष्टजाः वृष्टज इति वृष्टजाः। अच्छा वाजं वाजं सहस्रिणं सहस्रिणमिति सहस्रिणम्। अभिप्रियाणि प्रियाणि काव्या काव्या विश्वा विश्वा चक्षानः चक्षानो अर्षति अर्षतीत्यर्षति। हरिस्तुञ्जानः तुञ्जान आयुधा आयुधेत्यायुधा। समर्मृजानः मर्मृजान आयुभिः आयुभिरिभाः आयुभिरित्यायुभिः। इभो राजे एव सुव्रतः राजेवेति राजा इव सुव्रत इति सुव्रतः। श्येनो न वंसो वंसो सीदति सीदतीति सीदति। सनाः नो विश्वा विश्वा दिवः दिवो वसो वसुतो उतो पृथिव्याः उतो यत्युतो पृथिव्या अधि अधीत्यधि। पुरानयन्दो इन्दवाभार इन्दो इति इन्दो आभार भरेति भर। तरत्सः समन्दी मन्दी धावति धावति धारा धारा सुतस्य सुतस्यान्धसः अन्धसरित्यन्धसः। तरत्समन्दी धावति उस्रावे एत वेदवसूनां वसूनां मर्तस्य मर्तस्य देवी देव्यवासः अवासजित्यवासः। तरत्समन्दी धावति ध्वस्रजो पुरुषन्त्योः पुरुषन्त्योरा सहस्राणि पुरुषन्त्योरते पुरुषन्त्योः आसहस्राणि सहस्राणि दद्महे दद्मह यते दद्महे। तरत्समन्देधा आपते आययोः ययोस्त्रिंशतम् त्रिंशतं तना तना सहस्राणि च दत्माहे दत्माह इति दत्माहे तरत्समन्देधा आपते पवस्व गोजित् गोजिदश्वजित् गोजिदिति गोजित् अश्वजिद्विश्वजित् अश्वजिदित्यश्वजित् विश्वजित् सोमा विश्वजिदिति विश्वजित् सोमरण्यजित् रण्यजिदिति रण्यजित् प्रजावद्रत्नम् प्रजावदिति प्रजावत् रत्नमाभार आभार भरेति भर पवस्वाद्भ्यः अद्भ्यो अदाभ्यः अद्भ्य इत्यद्भ्यः अदाभ्यः पवस्व पवस्वौषाधीभ्यः ओषाधीभ्य इत्योषाधीभ्यः पवस्व धिषणाभ्यः धिषणाभ्यजिति धिषणाभ्यः त्वं सोम सोमपवमानः पवमानो विश्वानि विश्वानि दुरिता दुरिता तहर दुरितेति दुहिता तरेति हितरा कविः सीद सीदनि निबर्हिषि बर्हिषेति बर्हिषि पवमानः स्वाहा स्वर्विदः विदो जायमानः जायमानो भवः अभवो महान् महानिति महान् इन्दो विश्वान् इन्दो इतीन्दो विश्वान् अभि अभीत् हिदासि असीत्यासि प्रगायत्रेण गायत्रेण गायत गायत पवमानं पवमानं विदर्शनिं विदर्शनिमिति विदर्शनिम् इन्दं सहस्रचक्षसं सहस्रचक्षसमिति सहस्रचक्षसं तन्त्वा त्वा सहस्रचक्षसं सहस्रचक्षसमथो सहस्रचक्षसमिति सहस्रचक्षसम् अथो सहस्राभर्णसम् अथो इत्यथो सहस्राभर्णसमिति सहस्रभर्णसम् अतिवारं वारमपाविशुः अपाविशुरित्यापाविशुः अतिवारान् वारान् पवमानः पवमानो असिष्यदत् असिष्यदत् कलशान् असिष्यददित्यासिष्यदत् कलशान् अभि अभिधापति धावतीति धावति इन्द्रस्य हार्दि हार्द्य आविशन् आविशन्नित्याविशन् इन्द्रस्य सोम सोमराधासे राधाशेषं शम्पावस्व पवस्व विदर्शने विदर्शनगते विदर्शने प्रजावद्रेताः प्रजावदति प्रजावत् रेत आभार आभार भरेति भर अया वीति वीति परे परिस्रव स्रवजः यस्ते तजिन्दो इन्दो मदेषु इन्दो इतीन्दो मदेष्वा एत्या अवाहन्नवतीः अवाहन्नित्यव अहन् नवतीर्नव नवेति नव पुरः सद्यः सद्य इच्छाधीये इच्छाधीये दिवो दासाय इच्छाधीय इति इच्छाधीये दिवो दासाय शम्बारम् दिवो दासायेति दिवाः दासाय शम्बारमिति शम्बारम् अधत्यं यन्तुर्वशम् तुर्वशं यदुम् यदुमिति यदुम् परिहिनः नो अश्वम् अश्वामश्ववित् अश्वविद्गोमहत् अश्वविदित्यश्ववित् गोमहदिन्दो गोमदिति गोमहत् इन्दो हिरण्यवत् इन्दो इति इन्दो हिरण्यवदिति हिरण्यवत् क्षरा सहस्रिणीः सहस्रिणीरिषाः इष इतीषाः पवमानस्य ते वयं वयं पवित्रं पवित्रहमभ्युन्दतः अभ्युन्दतजत्याभि उन्दतः सखित्वमावृणीमहे सखित्वमिति सखित्वम् आवृणीमहे वृणीमह यते वृणीमहे ये ते पवित्रं पवित्रमूर्मजाः कूर्मयो अभिक्षरन्ति अभिक्षरन्ति धारहज अभिक्षरन्तीत्याभिक्षरन्ति धारजेति धारहज तेभिर्नः नः सोम सोममृळय मृळयेति मृळय सदाः नः पुनानः पुनान आभार आभार भररयं रजं वीरवाती वीरवाती विषम् वीरवाती विते वीरवहति इषमितीषम् ईशा नः सोम सोम विश्वताः विश्वतयते विश्वताः एतमुत्यम् ओङ्गित्यो त्यन्दश दश क्षिपाः क्षिपो मृजन्ति। मृजन्ति सिन्धोमातरम् सिन्धोमातरमिति सिन्धोमातरम् सवा आदित्येभिः आदित्येभिरक्षत अक्षतेत्यक्षत समिन्द्रेण इन्द्रेणोत उत वायुना वायुना सुतः सुतजे एति एति पवित्रे पवित्र एत्या संसूर्यस्य सूर्यस्य रश्मिभिः रश्मिभिरते रश्मिभिः सनाः नो भगाय वायवे वायवे पूष्णे पूष्णे पवस्व पवस्व मधुमान् मधुमानिति मधुमान् चारुर्मित्रे मित्रे वरुणे वरुणे च चेति च उच्चाते ते जातं जातमन्धसः अन्धसो दिवि दिविषत् सद्भूमिः भूम्या दहते आदहते दत इति दते उग्रं शर्म शर्म महि महि श्रवाः श्रव इति श्रवाः येना विश्वानि विश्वान्यर्यः अर्य आद्युम्नानि आद्युम्नानि द्युम्नानि मानुषाणां मानुषाणामिति मानुषाणां सिषा आसन्तो वनामहे सिषा आसन्त इति सिषा आसन्तः वनामह इति वनामहे स्वनाः इन्द्राय यज्ञावे वरुणाय मरुद्भ्यः मरुद्भ्य इति मरुद्भ्यः वरिवो वित्परि वरिवो विदिति वरिवः वित् परिस्रव स्रवेति स्रव उपोषो उपो इत्युपो सुजातं जातमप्तुरम् अप्तुरं गोभिः अप्तुरमित्यप्तुरं गोभिर्भङ्गं भङ्गं परिष्कृतं परिकृतमिति परिकृतम् इन्दुं देवाः देवा अजासिषुः अजासिषुरित्याजासिषुः तमित् यद्वर्धन्तु वर्धन्तु नः नो गिराः गिरो वत्सं वत्सं संशिश्वारीरिव संशिश्वारीरिवेति संशिश्वारीः इव इन्द्रस्य इन्द्रस्य हृदं सनेः हृदं सनिर्ते हृदं सनेः अर्षा आनः न सोम सोमशं शङ्गवे गवे धुक्षस्व धुक्षस्व पिप्युषी पिप्युषीमिषम् इषमितेषम् वर्धा आसमुद्रम् समुद्रमुख्यम् मुख्या अमित्युक्थ्यम् पवमानो अजीजनत् अजीजनद्दिवः दिवश्चित्रम् चित्रान्न न तन्यतुम् तन्यतुमिति तन्यतुम् ज्योतिर्वैश्वानरम् वैश्वानरम् बृहत् बृहतिति बृहत् पवमानस्य ते रसाः रसो मदाः मदो राजन् राजन्नदुच्छुनः अदुच्छुनयत्यदुच्छुनः विवारम् वारमव्यम् अव्यमर्षति हर्षतीत्यर्षति पवमानरसाः रसस्तव तव दक्षाः दक्षोऽपि विराजति राजति द्युमान् द्युमानिति द्युमान् ज्योतिर्विश्वम् विश्वं स्वाहा स्वदृशे दृशजते दृशे यस्ते ते मदाः मदो वरेण्यः वरेण्यस्तेन तेन आपवस्व पवस्वान्धसा अन्धसेत्यन्धसा देवावीराघशंसः देवावीरिति देव अवीः अघशंसहेत्यघशंसः जघ्निर्वृत्रम् वृत्रमामित्रियम् अमित्रियम् सस्नेः सस्निर्वाजम् वाजम् दिवे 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 देवयते दिवे दिवे गोषा उ अश्वसाः गोसा इति गोसाः तूङ्गित्यो अश्वसा असि अश्वसा इत्यश्वसाः असीत्याति सम्मिश्लो अरुषः सम्मिश्ल इति सम्मिश्लः अरुषो भव भव सूपस्थाभिः सूपस्थाभिर्न सूपस्थाभिरिति सूपस्थाभिः न धेनुभिः धेनुभिरिति धेनुभिः सीदञ्छेनः श्येनो न योनिं योनिमा येत्य सपहवस्व पवस्वजः य आवीथ आविथेन्द्रम् इन्द्रम् वृत्राय हन्तहवे हन्तावयति हन्तहवे भव्रिवांसं महीः भव्रिवांसमिति भव्रिवांसं महीरपः अपयत्यपः सुवीरा आसो वयम् सुवीरा आसगिति सुवीरा आसः वयं धना। धना जयेम जयेम सोम सोममेध्वः मेध्वजितिः मेध्वः पुरानो वर्ध वर्धनः नो गिराः गिरजति गिराः त्वोता आसस्तव त्वोता आसजति त्वा ऊतासः तवावास अवासास्याम स्यामा वन्वन्ताः वन्वन्ता आमुराः आमुरजित्यामुराः सोमव्रतेषु व्रतेषु जागृहि जागृहीतिः जागृहि अवघ्नन् पहपते अवघ्नन्नित्यापघ्नन् पवते मृधाः मृधोप अपसोमाः सोमो अराअप्नः अराअप्नजित्यराअप्नः गच्छन्निन्द्रस्य इन्द्रस्य निष्कृतम् निष्कृतमिति निष्कृतम् महोनाः नो राजः राज आभार आभार भरपवहमान पवहमान जहि जहि मृधाः मृध इति मृधाः रास्वे इन्दो इन्दो वीरवहत् इन्दो इति इन्दो वीरवत्यशाः वीरवदिति वीरवहत् यश इति यशाः नत्वा त्वा शतं शतं च नः हृताः हृतो राधाः राधो दित्सन्तम् दित्सन्तमामिहिनन् आमिहिनन् मिनन्नितिः मिनन् यत्पुनानः पुनानो मखस्यसे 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 पवस्वेन्दो इन्दो वृषा इन्दो इति इन्दो वृषा आसुतः सुतः कृधि कृधीनाः नो यशसाः यशसो जने जन इति जने विश्वा अप अपद्विषाः द्विषो जहि जहीति जहि अस्य ते सख्ये सख्ये भजम् भजम् तप तवे इन्दो इन्दो द्युम्ने इन्दो इति इन्दो द्युम्न उत्तमे उत्तम इत्युत्तमे सासह्यामः पृतन्यतः ससह्यामेति ससह्याम पृतन्यत इति पृतन्यतः या ते भीमानि भीमान्यायुधा आयुधा तिग्मानि तिग्मानि सन्ति सन्ति धूर्वाणे धूर्वाण इति धूर्वाणे रक्षा समस्य समस्य नः नो निरः नित इति नितः एते आसृग्रम् असृग्रमिन्दावः इन्दावस्थिरः तिरः पवित्रम् पवित्रामाशवाः आशवयत्याशवाः विश्वा अन्यभि अभिसौभागा सौभगेति सौभागा विघ्नन्तो दुरिता विघ्नन्त इति विघ्नन्ताः दुरिता पुरु दुरितेति दुहिता पुरु सुगा सुगा तोकाय सुगेति सुगा तोकाय वाचिनाः वाचिन इति वाचिनाः तना कृण्वन्ताः कृण्वन्तो अर्वहते अर्वहत इत्यर्वहते कृण्वन्तो वरिवः वरिवो कवे कवेभिः अभ्यर्षन्ति अर्षन्ति सुष्टुतिम् सुस्तुतिमिति सुस्तुतिम् इरामस्मभ्यम् अस्मभ्यम् संयतम् संयतमिति संयतम् असाव्यंशुः अंशुर्मदा अहज मदा अजाप्सु अप्सु दक्षाः अप्सु दक्षो गिरिष्ठाः गिरिस्था इति गिरिस्थाः श्येनो न योनिम् योनिमासः तत् आसः तत् असतदित्यः सतत् शुभ्रमन्धाः अन्धो देववा आतम् देववा आतमप्सु देववा आतमिति देवा वा आतम् अप्सु धूतः अप्स्वित्यप्सु धूतो नृभिः नृभिः सुतः नृभिरिति नृभिः सुतयति सुतः सुतन्ति गावाः गावः पयोभिः पयोभिरिति पजाभिः आदि इमश्वम् अश्वन्न न हेतारः हेतारोषु ओशुभन् अशु ओशुभन्नमृता अहज अमृताजेत्यमृता अहज मध्वो रसम् रसम् सधमाते सधपातचिते सधमाते यास्ते ते धाराः धारा मधुश्च्युताः मधुश्च्युतोऽसृग्रम् मधुश्च्युतजते मधुश्च्युताः असृग्रमिन्दो इन्द ऊतजे इन्दो इति इन्दो ऊतजत्योतजे ताभिः पवित्रम् पवित्रमासहतः आसहतः असरजत्यासतः सो अर्ष अर्षेन्द्र अहज इन्द्र अज पीतरे पीतरे तिरः तिरो रोमा आणी रोमा अन्यव्यजा अव्यजेत्यव्यजा सीदन्योना। यो नावनेषु वनेष्वा एत्या त्वमिन्दो इन्दो परि इन्दो इति इन्दो परिस्रव स्रवस्वारिष्ठः स्वारिष्ठो अङ्गिरोभ्यः अङ्गिरोभ्यजत्यङ्गिरहभ्यः परिवो विद्घृतम् परिवो विदते परिवः वित् घृतम् पजाः पज इति पजाः अजम् विचर्षणिः विचर्षणिर्हितः विचर्षणिरिति विचर्षणिः हितः पवहमानः पवहमानः सः सते एतति चेततीति चेतति हिन्वान आप्यम् आप्यम् बृहत् बृहतिति बृहत् एष वृषा वृषा वृषव्रतः वृषव्रतः पवहमानः वृषव्रत इति वृषव्रतः पवहमानो अशस्तिः अशस्तिहेत्यशस्तिः करद्वसोनि वसोनि दाशुषे दाशुरजते दाशुटे आपहवस्व पवस्व सहस्रिणम् सहस्रिणम् रजिम् रजिम् गोमन्तम् गोमन्तमश्विनम् गोमन्तमिति गोमन्तम् अश्विनमित्यश्विनम् पुरुश्चन्द्रम् पुरुस्पृहम् पुरुचन्द्रमिति पुरुचन्द्रम् पुरुस्पृहमिति पुरुस्पृहम् एषस्यः स्य परि परिहृच्यते ऋच्यते मर्मृज्यमानः मर्मृज्यमान आयुभिः आयुभिरित्याजुभिः उरुगायः कविक्रातुः उरुगाजयत्योरुगाजः कविक्रारुति कविक्रातुः सहस्रोतिशतामाघः सहस्रोतिरिति सहस्र ऊतिः शतामाघो विमानाः शतमाघ इति शतमाघः विमानो रजसः विमानजते भीमानाः रजसः कविः कविरिति कविः इन्द्राय पवते पवते मदाः मद इति मदाः गिरा जातः जात इह इह स्तुतः स्तुत इन्दोः इन्दुरिन्द्राय इन्द्राय धीयते धीयत इति धीयते वीर्यो न यो न वसता विहिव वसता विवेति वसतौ इहिव पवमानः सुतः सुतो नृभिः नृभिः सोमाः नृभिरिति नृभिः सोमो वाचहमिव वाचहमिवासरत् वाचः विवेति वाचम् इव असरदित्यातरत् चमोषु शक्माना शक्मानासनम् आसनमित्यासनम् तन्त्रे पृष्ठे त्रिपृष्ठे त्रिबन्धुरे त्रिपृष्ठजति त्रिपृष्ठे त्रिबन्धुरे रथे त्रिबन्धुरजति त्रिबन्धुरे रथे युञ्जन्ति युञ्जन्ति जातः वे याताव इति जातः वे ऋषीणां सप्त सप्तधीतिभिः धीतिभिरिति धीतिभिः तं सोतारः सोतारो धनस्पृतम् धनस्पृतमाशुम् धनस्पृतमिति धनस्पृतम् आशुं वाजा अहज वाजा अजजातः वे याताव इति जातः वे हरिं हिनोत हिनोत वाजिनम् वाजिनमिति वाजिनम् आविशन् कलशम् आविशन्नित्या आविशन् कलशं सुतः सुतो विश्वाः विश्वा अर्षन् अर्षन्नभि अभिसृजाः सृज इति सृजाः शूरो न गोषु गोषु तिष्ठति तिष्ठतीति तिष्ठति आते त इन्दो इन्दो मदाय इन्दो इति इन्दो मदाजकं कम्पजाः पजो दुहन्ति दुहन्त्याजपाः आजपयत्याजपाः देवा देवेभ्यः देवेभ्यो मधु मध्विति मधु आनाः नः सोमं सोमं पवित्रे पवित्र आसृजत आसृजत सृजता मधुमत्तमम् मधुमत्तममिति मधुमत्तमम् देवेभ्यो देवश्रुत्तमम् देवश्रुत्तममिति देवश्रुतमम् एते सोमाः सोमा असक्षत असक्षत गृणानाः गृणानाः श्रवासे श्रवासे महे मह इति महे मरिन्तहमस्य धारः च मरिन्तमस्येति मरिन्तहमस्य धारदेति धारः च अभिगव्यानि गव्यानि वीतरे वीतरे नृम्णा नृम्णा पुनानः पुनानो अर्षसि अर्षसीत्यर्षसि सनद्वा आदः परि सनद्वा आरजति सनद् वा आदः परिस्रव स्रवेति स्रव उतनाः नो गोमहतीः गोमातीरिषाः गोमातीरिति गोमहतीः इतो विश्वाः विश्वा अर्ष। हर्षपरिष्टुभाः परिस्तुभजते परिस्तुभाः ऋणानो जमदग्निना जमदग्निनेति जमत् अग्निना पवस्व वाचः वाचो अग्रियः अग्रियः सोमा सोमा चित्राभिः चित्राभिरूतिभिः ऊतिभिरित्योतिभिः अभिविश्वानि विश्वानि काव्या काव्येति काव्या त्वं समुद्रया समुद्रया अपः अपो अग्रियः अग्रियो वाचाः वाचा ईरयन् ईरयन्तीरयन् पवस्व विश्वमेरज विश्वमेरजेति विश्वम् एरज तुभ्येमा इमा भुवहना भुवहना कवे कवे महिम्ने महिम्ने सोम सोम तस्थिरे तस्थिर इति तस्थिरे तुभ्यामर्षन्ति अर्षन्ति सिन्धावः सिन्धाव इति सिन्धावः प्रते ते दिवः दिवो न वृष्टजाः वृष्टजो धाराः धारा आयन्ति यञ्चतश्चताः असश्चतजत्यासश्चताः अभिशुक्राम् शुक्रामुपस्थिरम् उपस्थिरमित्युपस्थिरम् इन्द्रायेन्दुम् इन्दुम् पुनीतना पुनीतनोग्रम् उग्रम् दक्षाहज दक्षाज साधानम् साधानमिति साधानम् ईशानम् वीतिराधतम् वीतिराधतमिति वीतिराधतम् पवमानरतः ऋतः कविः कविः सोमाः सोमः पवित्रम् पवित्रमासदत् आसदत् असददित्यः सदत् तथस्तोत्रे स्तोत्रे सुवीर्यम् सुवीर्यमिति सुवीर्यम् आपहवस्व पवस्व सहस्रिणम् सहस्रिणम् रजिम् रजिम् सोम सोम सुवीर्यम् सुवीर्यमिति सुवीर्यम् अस्मे श्रवांसि अस्मे इत्यस्मे श्रवांसि धारज धारजेति धारज इषमोर्जम् ऊर्जम् च पिन्वसे पिन्वस इन्द्राय इन्द्राय मत्सरन्तामः मत्सरन्तामजते मत्सरिन्नतमः चमोऽश्वानि आनि निशीतसि सीतसीति सीतसि सुत इन्द्राय इन्द्राय विष्णवे विष्णवे सोमाः सोमः कलशे कलशे अक्षरत् अक्षरदित्यक्षरत् मधुमान् अस्तु मधुमानिति मधुमान् अस्तु वाजवे वाजभजते वाजवे एते असृग्रम् असृग्रमाशवाः आशवोति अतिह्वरांसि ह्वरांसि बभ्रवाः बभ्रभजते बभ्रवाः सोमा ऋतस्य ऋतस्य धारहज धारजेति धारहज इन्द्रम् वर्धन्तः वर्धन्तो अप्तुराः अप्तुरः कृण्वन्ताः अप्तुरजत्यप्तुराः कृण्वन्तो विश्वम् विश्वमार्यम् आर्यमित्यार्यम् अपघ्नन्तो अराह्नः अपघ्नन्तजत्यापघ्नन्ताः अराह्नजत्यराह्नः सुता अनु अनुस्वम् स्वमारजाः आरजाः रजोभिः अभ्यर्षन्ति अर्षन्ति बभ्रवाः बभ्रभजते बभ्रवाः इन्द्रम् गच्छन्तः गच्छन्त इन्दावः इन्दावजते इन्दावः अजापः पस्व पवस्व धारहज धाराजायजा यजा सूर्यम् सूर्यमरोचयः अरोचयजत्यरोचयः हिन्वानो मानुषीः मानुषीरपः अपजित्यपः अयुक्तसूराः सूर एताशम् एताशम् पवहमानः पवहमानो मनौ मनावधि अधीत्यधि अन्तरिक्षेण जातः वे याता वयति जातः वे उदत्याः त्या हरिताः हरितो दश दश सूराः सूरो अयुक्त अयुक्त जातः वे जाता वयति जातः वे इन्दुरिन्द्राः इन्द्र इति ब्रुवन् ब्रुवन्निति ब्रुवन् परीतः इतो वायवे वायवे सुतम् सुतम् गिराः गिर इन्द्राय इन्द्राय मत्सरम् मत्सरमिति मत्सरम् अव्यो वारेषु वारेषु सिञ्चत सिञ्चतेति सिञ्चत प्रवहमानविदाः विदा रजम् रजमस्मभ्यम् अस्मभ्यम् सोम सोमदुष्टरम् दुस्तरमिति दुस्तरम् यो धूनाशाः। दूनाशो ओपनुष्यत दुर्नशगते दोः नशाः मनुष्यते मनुष्यत अभ्यर्ष सहस्रिणं रजिं गोमन्तं गोमन्तमश्विनं गोमन्तमिति गोमन्तम् अश्विनमित्यश्विनम् अभिवाचं वाचः बुत श्रवाः श्रपयति श्रवाः सोमो देवः देवो न सूर्याः सूर्योऽद्रिभिः अद्रिभिः पवते अद्रिभिरित्यद्रिभिः पवते सुतः सुतजते सुतः तथा आहनः कलशे रसं रसमिति रसम् एते धामादि धामान्यार्या आर्या शुक्राः शुक्रा ऋतस्य धारजेति धारहज वाचं गोमन्तं गोमन्तमक्षरन् गोमन्तमिति गोमन्तम् अक्षरन्नित्यक्षरन् सुता इन्द्राय वज्रिणे सोमा आसो दध्या आशिर इति दधि आशिरः पवित्रमति अत्यक्षरन् अक्षरन्नित्यक्षरन् सोम मधुमत्तमो राजे मधुमत्तमजिति मधुमत्तमः राजे अर्ष पवित्र एत्या मदोजः यो ते एव वीतामः देववीता भजति देवा वीतामः तमी मृडन्ति ईमिति मृडन्त्यायवाः आयवो हरिं नदीषु वाजिनमिति वाजिनम् इन्दुमिन्द्राय मत्सरमिति मत्सरम् आपः पवस्व हिरण्यवदश्वावत् हिरण्यवदिति हिरण्यवत् अश्वावत् सोम अश्ववदित्यश्ववत् सोमवीरवत् वीरवदिति वीरावत् वाचं गोमन्तमाभार गोमन्तमिति गोमन्तम् आभार भरेति भर परिवाजे वाजेन न वा वाजुगमव्याः वाजुगमिति वाजायुम् अव्यो वारेषु सिञ्चतेति सिञ्चत इन्द्राय मधुमत्तममिति मधुमत्तमम् कविं मृडन्ति मर्ज्यं धीभिर्विप्राः अवस्यवाः अवस्यवयत्यावस्यवाः वृषा कनिक्रदर्षति अर्षतेत्यर्षति वृषारन्धीभिः धीभिरप्तुरम् सोमम् अप्तुरमित्यप्तुरम् सोमामृतस्य ऋतस्य धारजेति धारहज मती विप्राः समस्वरन् अस्वरन्नित्यस्वरन् पवस्वदेव देवायुषक् आयुषकिन्द्रम् गच्छतु ते मदाः मद इति मदाः वायुमारोह आरोह रोह धर्मः धर्मनेति धर्मः पवमाननि नितो ओषसे तोषसे रजं सोम सोमश्रवाय्यम् श्रवाय्यमिति श्रवाय्यम् प्रियः समुद्रमावीश आवीश विषेतिः पित अपघ्नन् पवते अपघ्नन्नित्यपघ्नन् पवसे मृधाः मृधः क्रतुवित् सोम क्रतुविदिति क्रतुवित् सोममत्सरः मत्सरजति मत्सरः नुदस्वादे एवयुम् अरे एव युञ्जनम् अरे एव युमित्यरे एव युम् जनमिति जनम् पवहमाना अदक्षत सोमाः शुक्रासाः शुक्रास इन्दावः इन्दावः अभिविश्वा आनि काव्या काव्येति काव्या पवहमानास आशवः शुभ्रा असृग्रमिन्दावः इन्दावयते इन्दावः घन्तो विश्वाः विश्वा अपद्विषाः द्विष इति द्विषाः पवहमाना दिवः दिवस्परि पर्यन्तरिक्षात् अन्तरिक्षात् असृक्षतेत्यासृक्षत पृथिव्या अधि सा नहवे सा नहवे पुनानः सोमधारहज धारयेन्दो इन्दो विश्वाः। इन्दो इतीन्दो विश्व अप अपसृधाः सृध इति सृधाः जहि रक्षांसि रक्षांसि सुक्रतो सुक्रतो इति सुक्रतो अपघ्नन् सोम अपघ्नन्नित्यपघ्नन् सोमरक्षसाः रक्षसोभि अभ्यर्ष हर्ष कनिक्रतत् कनिक्रतदिति कनिक्रतत् युमन्तं शुष्मम् युमन्तमिति द्युमन्तम् शुष्मामुत्तमम् उत्तममित्युत्तमम् अस्मे वसोनि अस्मे इत्यस्मे वसोनि धारय धारय सोम सोमा दिव्यानि दिव्यानि पार्थिवा पार्थिवेति पार्थिवा इन्दो विश्वानि इन्दो इति इन्दो विश्वानि वार्या वार्येति वार्या वृषा सोम सोमद्युमान् द्युमान् असि द्युमानिति द्युमान् असि वृषा वृषा देव देव वृषव्रतः वृषव्रत इति वृषव्रतः वृषा धर्माणि धर्माणि दधिषे दधिष इति दधिषे वृष्ण्यस्ते ते वृष्ण्यम् वृष्ण्यं शवाः शवो वृषा वृषा वनम् वनं वृषा वृषा मदाः मदजिति मदाः सत्यं वृषन् वृषन् वृषा वृषेत् यदासि असीत्यासि अश्वो न चक्रतः चक्रतो वृषा वृषासं सङ्गाः गा इन्दो इन्दो सम् इन्दो इति इन्दो समर्वातः अर्वातजत्यर्वातः विनाः नो राजे राजे दुराः दुरो वृधे वृधेति वृधे असक्षत प्रवाजिनाः वाजिनो गव्या गव्या सोमा आसः सोमा आसो अश्वजा अश्वजेत्यश्वजा शुक्रासो वीरजा वीरजा शवाः वीरजेति वीरजा आशवजत्याशवाः शुम्भमाना ऋतायुभिर्मृज्यमानाः ऋतयुभिरित्यृतयोभिः मृज्यमाना गभस्त्योः गभस्त्योरिति गभस्त्योः पवन्ते वारे वारे अव्यये अव्यजयत्यव्यये ते विश्वा विश्वा दाशुषे दाशुषे वसु वसु सोमाः सोमा दिव्यानि दिव्यानि पार्थिवा पार्थिवेति पार्थिवा पवन्तामान्तरिक्ष्य आन्तरिक्ष्य अन्तरिक्ष्येत्यन्तरिक्ष्य पवमानस्य विश्ववित् विश्ववित् विश्वविदिते विश्ववित् प्रते ते सर्गाः सर्गा असृक्षत असृक्षतेत्यासृक्षत सूर्यस्येव न सूर्यस्येवेति सूर्यस्य इव न रश्मजाः रश्मज इति रश्मजाः केतुं कृण्वन् कृण्वन् दिवः दिवस्परि परिविश्वा विश्वा रूपा रूपाभि अभ्यर्षसे अर्षतेत्यर्षते समुद्रः सोम सोमपिन्वसे पिन्वस इति पिन्वसे हिन्वानो वाचम् वाचमिष्यसि इष्यसि पवमान पवमान विधर्मणे विधर्मणेति विधर्मणे अक्रान् देवः देवो न सूर्याः सूर्य इति सूर्याः इन्दुः पविष्ट पविष्टचेतानः चेतानः प्रियः प्रियः कवीनां कवीनां मति मतेति मते सृडदश्वम् अश्वं रथेरिव रथेरिवेति रथेः इव ऊर्मिर्यः यस्ते ते पवित्रे पवित्र आदे वावीः आदे वावीः देवावीः पर्यक्षारत् देवावीरिति देवावीः पर्यक्षारदिति परि अक्षारत् सीदं ऋतस्य ऋतस्य योनिं योनिमा एत्या सनाः नो अर्ष अर्ष पवित्रे पवित्र आमदाः आमदाः मदोजः यो ते एववीतमः देववीतामगते देववीतामः इन्दविन्द्र आय इन्दो इतीन्दो इन्द्र आय पीतरे पीतर इति पीतरे विषेपः वस्व अवस्वधाराया धाराया मृज्यमानः मृज्यमानो मनीषिभिः मनीषिभिरिति मनीषिभिः इन्दो रुचा इन्दो इतीन्दो रुचाभि अभिगाः। गा ईहि इहीति ईहि पुनानो वरिवः वरिवस्कृधे वृद्ध्योर्जम् ऊर्जं जनाः गिर्वणः गिर्वण इति गिर्वणः हरे सृजानः सृजान आशिरम् आशिरमित्याशिरम् पुनानो देववीतये देववीतय इन्द्रस्य देववीतय इति देववीतये इन्द्रस्य याहि याहि निष्कृतम् निष्कृतमिति निष्कृतम् युतानो वाजिभिः वाजिभिर्यतः वाजिभिरिति वाजिभिः यत इति यतः प्रहिन्वानासाः हिन्वानास इन्दावः इन्दवोच्छ अच्छा आसमुद्रम् समुद्रमाशवाः आशवयत्याशवाः धिया जूताः जूता आसक्षत असक्षतेत्यः सक्षत मर्मृजानास आयवाः आयवो वृथा वृथा आसमुद्रम् समुद्रमिन्दावः इन्दावयतीन्दावः अग्मन् ऋतस्य ऋतस्य योनिम् योनिमा येत्या परीणः नो याहि याह्यस्मयोः अस्मयोर्विश्वा अस्मयोरित्यस्मयोः विश्वा वसोनि वसोऽन्योजहसा ओजसेत्योजहसा पाहिनाः नः शर्म शर्म वीरवहत् वीरवदते वीरावहत् इमा आतिवह्निः वह्निरेताशः एताशः पदम् पदं योजानः युजान ऋक्वाभिः ऋक्वाभिरित्यृक्वाभिः प्रयत् यत्समुद्रे समुद्र आहीतः आहीतयत्याहीतः आयत् यद्योनिम् योनिम् हिरण्यजम् हिरण्यजमाशुः आशर्ऋतस्य ऋतस्य सीदहति सीदते सीदहति जहात्यप्राचेतसः अप्राचेतस यत्यप्राचेतसः अभिवेनाः वेना अनोषत अनोषते यक्षन्ति यक्षन्ति प्रचेतसः प्रचेतस इति प्रचेतसः मज्जन्त्यभिः चेतसः अविचेतस इत्यभिचेतसः इन्द्र आयेन्दो इन्दो मरुत्वहते इन्दो इति इन्दो मरुत्वते पवस्व पवस्व मधुमत्तमः मधुमत्तमजते मधुमत्तमः ऋतस्य योनिम् योनिमासतम् आसतमित्यासतम् तन्त्वा त्वा विप्राः विप्राः वचोविदाः वचोविदः परि वचोविदयते वचः विदाः परिष्कृण्वन्ति कृण्वन्ति वेधसाः वेधत इति वेधसाः सन्त्वा त्वा मृजन्ति मृजन्त्यायवाः आयवयत्यायवाः प्रसन्ते ते मित्रः मित्र अर्यवा अर्यवा पिबन्ति पिबन्ति वरुणः वरुणः कवे कवजतिः कवे पवहमानस्य मरुताः मरुत इति मरुताः त्वं सोम सोम विपश्चितम् विपश्चितम् पुनानः विपश्चितमिति विपश्चितम् पुनानो वाचम् वाचः मिष्यसे इष्यसेति इष्यसे इन्दो सहस्राभर्णसम् इन्दो इति इन्दो सहस्राभर्णसमिति सहस्राभर्णसम् उतो सहस्राभर्णसम् उतो यद्युतो सहस्राभर्णसम् वाचम् सहस्राभर्णसमिति सहस्राभर्णसम् वाचम् सोम सोममखस्युपम् मखस्युपमिति मखस्युपम् पुनानयन्दो इन्दवाभार इन्दो इति इन्दो आभार भरेति भर पुनानयन्दो इन्दवेषा इन्दो इति इन्दो येषाम् पुरोहूत पुरोहूत जनानाम् पुरोहूतेति पुरोहूत जनानामिति जनानाम् प्रियः समुद्रम् समुद्रमावीश आवीश विषेतिः पिता दविद्युदत्या रुचा परिष्टो भन्त्या परिष्टो भन्त्या कृपा परिस्तो भन्त्येति परिस्तो भन्त्या कृपेति कृपा सोमाः शुक्राः शुक्रा गवा आशिरः गवा आशिरजिति गो आशिरः हिन्वानो हेतृभिः हेतृभिर्जतः हेतृभिरिति हेतृभिः यत आवाजम् आवाजम् वाजम् वाजी वाज्यक्रमेत् अक्रमेदित्यक्रमेत् सीदन्तो वनुषाः वनुषो यथा यथेति यथा पृथक् सोम सोमस्वस्तये स्वस्तये सञ्जग्मानः सञ्जग्मानो दिवः। सञ्जग्मानयते सां जग्मानः दिवः कविः कविरिति कविः पवस्व सूर्याः सूर्यो दृशे दृशयते दृशे हरिः ॐ इति सप्तमाष्टके प्रथमोऽध्यायः। ஸ்ரீ குருப்யோ நமஹ. ஸ்ரீ ஆச்சாரியருடைய பரிபூர்ண அனுகிரகத்தோடு இந்த ஆஸ்திக தர்மம் என்றுதான் இந்த ஸ்தாபனமானது ஆஸ்திக மகாஜனங்கள் அனைவருக்கும் பலவிதமான சத்காரியங்களில் ஈடுபடும்படியாக பிரேரணை பண்ணி வருது. அந்த ரீதியில் முக்கியமாக நமக்கு சந்தியாவந்தனமானது ரொம்ப முக்கியமானது. ஸ்ரீ ஆச்சாரியருடைய உத்தரவின் பேரில் திராவிட சம்பிரதாயம் தமிழ், சமஸ்கிருதம், மலையாள மொழிகளிலும், ஆந்திர சம்பிரதாயம் தமிழ், சமஸ்கிருதம், தெலுங்கு லிபிகளிலும் இந்த புஸ்தகமானது வெளியிடப்பட்டுள்ளது. மேலும் இந்த கர்மாக்களை செய்வதற்கு பஞ்சாங்கம் மிகவும் முக்கியமானது. அந்த பஞ்சாங்கமானது வாக்கிய முறைகளிலும் திருக்கணித முறைகளிலும் கணிக்கப்பட்டு பாரம்பரியமாக வருகிறது. அது நாம் இருக்கும் இடத்தின் சூரிய உதயத்தை மையமாக கொண்டோ அல்லது சமீபத்திய இடத்தின் சூரிய உதயத்தை மையமாக கொண்டோ கணிக்கப்பட்டு இருந்தால்தான் சரியான ஒரு அது கணிதமானது பூர்ணமாக இருக்கும் என்பதனால் நமது ஆஸ்திக தர்மம் பப்ளிகேஷன் மூலமாக இந்தியாவின் முக்கிய நகரங்களான சென்னை, மும்பை, டெல்லி, கல்கத்தா, பெங்களூர், ஹைதராபாத் மற்றும் கோயம்புத்தூர், மதுரை, தஞ்சாவூர் போன்ற நகரங்களுக்கும் சேர்த்தும் 9 இடங்களுக்காக இந்த பஞ்சாங்கம் அளிக்கப்பட்டு கடைகளிலும் ஸ்தாபனங்களிலும் மட்டங்களிலும் மேலும் நேரடியாகவும் விற்பனை செய்து வருகிறோம். அனைவரும் அதனை பெற்று கர்மாக்களை சரிவர செய்யுமாறு கேட்டுக்கொள்கிறோம். அனைவரும் ஆஸ்திக தர்மம் .org என்னும் இணையதளத்தின் மூலமாக நாம் அதில் இருக்கக்கூடியதான விடயங்களை பெற்றுக்கொண்டு மேலும் சந்தேகங்களுக்கு 9940100056 என்ற நம்பருக்கு வாய்ஸ் மெசேஜ் செய்து வாட்ஸ்அப் மூலமாக வாய்ஸ் மெசேஜ் செய்து தங்களுடைய சந்தேகங்களை போக்கிக் கொண்டு இந்த இணையதளத்தின் மூலமாக வெளியிடப்பட்டுள்ள ஆவணிவட்ட சங்கல்பம், தர்ப்பண சங்கல்பங்கள், விரத பூஜா சங்கல்பங்களையும் பெற்று அனைவரும் கர்மாக்களை செய்வோம், பலனை அடைவோம், பிறவி பயனை அடைவோமாக. ஹரஹர சங்கர, ஜெய ஜெயசங்கரா.